वाक्केन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्य शिल्पनैपुणम्। ओके, अनुवर्तन। श्री गुरुभ्यो नमः। अवगतं खलु ह्यस्तनम्? यः किं चिन्तितम् इति चेत् तत्र एकवर्णवच्च इति वक्तव्यं भवति। यदि वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षः स्वीक्रियते तर्हि एकवर्णवच्च इति वार्तिकं वक्तव्यम् इति दोषः उक्तः आसीत्। किमर्थम् इति चेत् यदि एकवर्णवच्च इति न उच्यते तर्हि एकारादिषु अच्द्वयमस्ति इति कृत्वा द्व्यत्वमादाय तत्र कार्याणि स्युः। अतः तन्माभूत् इति कृत्वा किं कर्तव्यम्, एकवर्णवच्च इति वक्तव्यम् इति तत्र उक्ते सति तत्र गोनौ इति ग्रहणं यद् सूत्रेषु कृतमस्ति तद् ज्ञापकं भवति। नास्ति दीर्घे द्व्यदिलक्षणं कार्यं न भवति इत्यत्र इत्यपि तत्र अस्माभिः चिन्तितम्। इतः परम् एतावता इतः परं किं चिन्तनं क्रियते इति चेत् एतावता ये दोषाः उक्ताः ते सर्वेपि दोषाः एकेनैव समाधानेन वार्यन्ते। अयं तु सर्वेषामेव परिहारः इति अग्रे इतः परं वार्तिकम् आरभ्यते। पठन्ति वा? श्रूयते खलु? नमस्कारः आचार्य, श्रूयते। पठन्ति वा तर्हि केऽपि? समाधानवार्तिकं तथैव पठनीयं न आचार्य? हा, सत्यं। हा, नाव्यपकृत वृत् किमस्ति? नाव्यपवृत्तस्य नाव्यपवृत्तस्य आवर्यस्य अवयवस्य अस्ति। एतत् न दृश्यते आचार्य सम्यक्। आम्, अवयवस्य तद्विधि यथा द्रव्येषु भाष्यं न नाव्यपवृत्तस्य अवयवस्य अवयव आश्रयः यथा द्रव्येषु तद् यथा द्रव्येषु सप्तदश सामिध्येन्यः भवन्ति इति न दशाः किमस्ति आत्नि किमस्ति आचार्य? रत्नी एव अस्ति वा? अहं चिन्तितवती तत्र विसर्ग अस्ति वा? क्षम्यतां। सप्तदशारत्नी मात्रं काष्ठमग्नावभ्यां धीयते अभ्याधीयते। आम्। इतः परम् अत्र एतावत्पर्यन्तं ये दोषत्रयं यद् दर्शितं तद् अनेन वार्यते। कथम् इति चेत् वार्तिकमुच्यते न अव्यपवृत्तस्य अवयवस्य तद्विधिः यथा द्रव्येषु। अव्यपवृत्तस्य इत्यनेन किम् उच्यते इति चेत् अव्यपवृत्तस्य इत्युक्ते अभिन्नस्य इत्यर्थः। अव्यपवृत्तस्य अवयवस्य अर्थात् अभिन्नस्य अवयवस्य न तद्विधिः। तद्विधिः इत्युक्ते अवयव आश्रितविधिः न भवति इत्यर्थः। यथा एकं दृष्टान्तमपि दर्शयन्ति, यथा द्रव्येषु इति। कथं तत्र द्रव्येषु इति चेत् 17 सामिध्येन्यो भवन्ति इति तत्र यागे 17 काष्ठानि संस्थाप्यन्ते। अस्तु वा? मन्त्र उच्चारणपुरस्सरं काष्ठ संस्थापनं क्रियते। तत्र अरत्नी इति किञ्चित् परिमाणविशेषः। यथा अस्माभिः
केजि इत्यादिकं सर्वम् उच्यते तथा अरत्नी इति परिमाणविशेषः। तर्हि 17 संख्या तत्र यागे एकमेव काष्ठं 17 अरत्नी परिमाणयुक्तं न संस्थाप्यते। तर्हि किं क्रियते इत्युक्ते 17 संख्यकाः एव काष्ठाः तत्र संस्थाप्यन्ते अग्नौ। सम्यक् वा? किं 17 संख्यकाः एव काष्ठाः तत्र संस्थाप्यन्ते, न तु 17 अरत्निमात्रम् एकमेव काष्ठम् अग्नौ न संस्थाप्यते। अर्थात् अभिन्ने एकस्मिन्नेव काष्ठे भेदमादाय कार्यं न क्रियते। कथञ्चित् 17 काष्ठानि तत्र संस्थापनीयानि खलु। किं कुर्मः? एकमेव काष्ठं तावत् परिमाणयुक्तं संस्थापयामः इति कदापि न क्रियते। तर्हि किं क्रियते इत्युक्ते भिन्नं भिन्नमेव काष्ठं संस्थाप्यते अग्नौ। एकस्मिन्नेव अभिन्ने काष्ठे भेदम् आदाय अस्माभिः किञ्चित् कार्यं न क्रियते। यथा तथा अत्रापि अभिन्ने एकारे भेदमादाय अकारम् अथवा तु इकारम् आदाय किञ्चित् कार्यं न क्रियते इत्यर्थः। सम्यक् वा? यतः समुदाये विद्यमानः यः अवयवः सः अवयवः अभिन्नः, समुदायेन सह तस्य अभेदः वर्तते इति कृत्वा तत्र भेदमादाय किञ्चित् कार्यं कर्तुं न शक्यते इत्यर्थः। स्पष्टं वा? स्पष्टम्। तर्हि वर्णग्रहणेन वर्णैकदेशाः गृह्यन्ते इति पक्षे सन्ध्यक्षरे समानाक्षरविधिप्रतिषेधः, पुनश्च दीर्घे ह्रस्व विधिप्रतिषेधः, एकवर्णवच्च इति यद्वार्तिकत्रयं पूर्वं नाम दोषत्रयं यद्दर्शितं तद् इदानीम् अनेन वारितं भवति। यतः भेदमादाय तत्र समुदायकार्यं न कुत्रापि क्रियते, तस्मात् तत्रापि न भवति इति कृत्वा पूर्वं ये दोषाः उक्ताः ते दोषाः वारिताः भवन्ति। न अव्यपवृत्तस्य अवयवस्य अवयव आश्रयः विधिः भवति यथा द्रव्येषु, तद्यथा द्रव्येषु 17 सामिधेन्यो भवन्ति इति न 17 रत्निमात्रं काष्ठम् अग्नौ अभ्याधीयते। स्पष्टं खलु? आम् आचार्य। अग्रे पठन्ति वा प्रदीपम्? न अव्यपवृक्तस्य इति व्यपवर्गः व्यपवृक्तं भेदः तेन अव्यपवृक्तस्य अभिन्न बुद्धिविषयस्य एकत्वालम्बन ज्ञानग्राह्यस्य समुदायस्य यः तस्मिन् तद्विधिः पृथग्भूत वर्णविधिर्न भवति इत्यर्थः। अव्यपवृक्तस्य अवयवस्य इति व्यधिकरणे षष्ठ्यौ अव्यपवृक्तस्य समुदायस्य यः अवयवस्तस्य इत्यर्थः। न हि सम्भवमात्रेण कार्याणि क्रियन्ते अपितु यत्र तद्बुद्धिरस्ति तत्रैव इत्यर्थः। माशा न भोक्तव्याः इति निषेधस्तु मिश्रेष्वपि वर्तते। तत्र तद्बुद्धि तद्रसास्ति तद्बुद्धि आस्वादन संभवात्। सप्तदशेति समिधेनी शब्दः ऋचां वाचकः साहचर्यात् काष्ठेषु वर्तते। तत्र 17 हस्ते काष्ठे 17 काष्ठानि इति बुद्धेः अभावान्न तस्य अभ्याधानम्। सम्यक्। इदानीम् अत्र प्रदीपे किम् उच्यमानमस्ति इति चेत् तत्र न अव्यपवृत्तस्य इति वार्तिके एकं दलमस्ति। तर्हि व्यपवर्गः इत्यस्य व्यपवृत्तम् इत्यर्थः। व्यपवृत्तं नाम भेदः इत्यर्थः। अव्यपवृत्तं नाम अभेदः इत्यर्थः। तर्हि अव्यपवृत्तस्य अर्थात् विषयस्य एकत्वालम्बन ज्ञानग्राह्यस्य समुदायः कीदृशः
एकारसमुदायः कीदृशः इति चेत् अभिन्नबुद्धिविषयः एकत्वालम्बनज्ञानग्राह्यः। तत्र एकारे अकार इकार इति किं नास्ति, भेदः नास्ति, तर्हि भेदविषयकबुद्धिः नास्ति तत्र। तर्हि अभिन्नबुद्धिविषयस्य एकत्वालम्बनज्ञानग्राह्यस्य एकत्वमेव, एकारे किमस्ति, एकत्वं वर्तते, तर्हि एकत्वालम्बनज्ञानग्राह्यः वर्तते एकाररूपः समुदायः। तादृशस्य समुदायस्य यः अवयवः वर्तते, अकार इकारादयः ये अवयवाः, तस्मिन् अकार इकारादिषु अवयवेषु तद्विधिः इत्युक्ते अवयव आश्रितविधिः इत्यर्थः। पृथग्भूतवर्णविधिः इति अतः तत्र लिखितमस्ति। पृथग्भूतवर्णविधिः इत्युक्ते पृथक् इत्यनेन अत्र अकार इकारादयः स्वीकर्तव्याः। ते पृथग्भूतवर्णविधिः तत्र न भवति इत्यर्थः। एकारे एकत्वावलम्बन ज्ञानग्राह्यत्वमस्ति इति कृत्वा तत्र पुनः भेदः नास्ति। तर्हि तत्र किं न भवति, अकार इकारं निमित्तीकृत्य किञ्चित् कार्यमपि न भवति इत्यर्थः। व्यपवर्गः व्यपवृत्तं भेदः तेन अव्यपवृत्तस्य अर्थात् अभिन्नबुद्धिविषयस्य एकत्वालम्बनज्ञानग्राह्यस्य समुदायस्य यः अवयवः तस्मिन् तद्विधिः, तदित्यनेन शब्देन प्रकृते अवयवविधिः इत्यर्थः स्वीकर्तव्यः। तद्विधिः अग्रे लिखन्ति अपि पृथग्भूतवर्णविधिः न भवति इत्यर्थः। स्पष्टम्? आम्। आम्। तत्र अव्यपवृत्तस्य अवयवस्य इति उभयत्रापि षष्ठी श्रूयते। तर्हि इयं षष्ठी या वर्तते सा सामानाधिकरण्ये वर्तते वा वैयधिकरण्ये वर्तते वा इति प्रश्ने अत्र किम् अग्रे उच्यते इति चेत् सामानाधिकरण्ये यदि षष्ठी स्वीक्रियते तर्हि पश्यन्तु, अवयवः यः वर्तते सः सर्वदापि समुदायेन सह अभिन्नः भवति। सत्यं खलु? समुदाये अवयवः सर्वदापि अभेदेन तस्य समुदायेन सह तस्य भेदः न भवति। तर्हि सर्वदापि यः अवयवः सः सर्वदा समुदाये अव्यपवृत्तः एव भवति इत्यतः अवयवः समुदायात् भिन्नः इत्यर्थः प्राप्यते। अवयवः सर्वदापि समुदायेन सह अभिन्नः भवति इत्यतः अवयवः समुदायात् भिन्नः इत्यर्थः प्राप्यते। तर्हि अभेदः आयातः। अभेदः इति कृत्वा अत्र इदानीं किं पश्यन्तु, अवयवः सर्वदापि समुदायेन सह अव्यपवृत्तः एव भवति इति कृत्वा पुनः अत्र अव्यपवृत्तदलस्य अपेक्षा अस्ति वा? यदि सामानाधिकरण्ये षष्ठी उच्यते तर्हि अयमर्थः प्राप्यते। अव्यपवृत्तस्य अवयवस्य, अव्यपवृत्तशब्दस्य साक्षात् अवयवेन सह अन्वयः क्रियमाणः अस्ति, तर्हि अव्यपवृत्तस्य अवयवस्य अभिन्नस्य अवयवस्य इत्यर्थः प्राप्तः। सर्वदापि अवयवः यः अस्ति सः समुदायेन सह अभिन्नः एव खलु भवति, कदापि भेदः नास्ति। तर्हि तत् ज्ञापयितुं पुनः अभेदः तत्र वर्तते इति ज्ञापयितुं पुनः अव्यपवृत्तस्य इति दलम् अपेक्षितं वा? नापेक्षितं। नापेक्षितं। यदि सामानाधिकरण्यम् इति स्वीक्रियते तर्हि अव्यपवृत्तस्य इति दलस्य व्यर्थता स्यात्। अतः अत्र किम् उच्यते, अत्र सामानाधिकरणे षष्ठी नास्ति, अपि तु व्यधिकरणे षष्ठी वर्तते। तेन कः अर्थः प्राप्यते इत्युक्ते अव्यपवृत्तस्य इति यः शब्दः वर्तते तस्य अवयवेन सह अन्वयः नास्ति, अपि तु समुदायेन सह अन्वयः क्रियते। तर्हि अव्यपवृत्तस्य समुदायस्य यः अवयवः वर्तते तस्य इत्यर्थः प्राप्यते। अव्यपवृत्तः अत्र समुदायः, समुदायेन सह अव्यपवृत्त इति दलस्य अन्वयः क्रियते। तर्हि अव्यपवृत्तः यः समुदायः तादृशस्य यः अवयवः वर्तते तस्य इत्यर्थः प्राप्यते। अव्यपवृत्तस्य अवयवस्य इति व्यधिकरणे षष्ठ्यौ
अव्यपवृत्तस्य समुदायस्य यः अवयवः तस्य इत्यर्थः इति उक्तमतः। सम्यक्? आम् आम् आचार्य, किन्तु तर्हि अत्र लक्षणा स्वीकृता अस्ति वा? किमर्थं लक्षणा? इत्युक्ते अत्र अव्यपवृत्तस्य समुदायस्य इति। समुदायः अत्र अभिन्नः वर्तते इत्यर्थः। अभेदः किन्तु अनेन समुदायेन सह एव वाक्येन, खलु। आम्, किन्तु अनेन वाक्येन केवलम् अव्यपवृत्तस्य अवयवस्य इत्यनेन अव्यपवृत्तस्य समुदायस्य अवयवस्य इति कथं ज्ञानं भवति आचार्य? इदानीं पश्यन्तु, सामानाधिकरण्येन षष्ठी स्यात् तर्हि अव्यपवृत्तस्य अवयवस्य इति अवयवेन सह अव्यपवृत्तदलस्य किं स्यात्? अन्वयः स्यात्। सम्यक् वा? यदि सामानाधिकरण्ये आम्, तत्र षष्ठ्यौ तर्हि, परन्तु अत्र अधुना किं नास्ति? सामानाधिकरण्यं नास्ति। तर्हि अव्यपवृत्तत्वं कुत्र उच्यमानमस्ति इति चेत् अव्यपवृत्तत्वं समुदाये उच्यमानमस्ति। अवयवः सर्वदापि समुदाये खलु भवति। आम्, तर्हि अव्यपवृत्तः कः? समुदायः। समुदायः समुदाय। अव्यपवृत्तः इति उच्यमानम्। यः अभिन्नः समुदायः, यस्मिन् समुदाये अभेदः वर्तते, तादृशसमुदायस्य यः अवयवः इत्यर्थः उच्यमानः अस्ति। अस्तु हम्म? अस्तु अस्तु। अग्रे अग्रे इदानीं किं वदन्ति इत्युक्ते, केवलं सम्भवमात्रेण किमपि कार्यं न भवति। सम्भवमात्रेण इत्युक्ते इदानीं तत्र किमस्ति? अकारः वर्तते, एकारे अकारः अस्ति, सम्यक् वा? परन्तु केवलं तत्र अकारः तावदेव वर्तते, अकारे अत्वं तु नास्ति। तर्हि केवलम् अकारः वर्तते इति मात्रेण किं न भवति? तत्र तन्निमित्तकं कार्यं किञ्चित् कर्तुं न शक्यते। यत्र अत्वम् इति बुद्धिः यत्र वर्तते तत्र केवलम् अकस्सवर्णे दीर्घः इत्यादि यानि कार्याणि सन्ति तानि कार्याणि कर्तुं शक्यन्ते। केवलम् अकारः अस्ति इति कृत्वा, सम्भवः अस्ति इति मात्रेण अस्माभिः किं कर्तुं न शक्यते? किमपि कार्यं कर्तुं न शक्यते तत्र। अतः अग्रे वदन्ति, न हि सम्भवमात्रेण कार्याणि क्रियन्ते, अपि तु यत्र तद्बुद्धिः अस्ति तत्रैव इत्यर्थः। तद्बुद्धिः इत्युक्ते अत्वबुद्धिः यत्र अस्ति तत्र केवलं तन्निमित्तकं कार्यं क्रियते इत्यर्थः, न तु यत्र यत्र अकारः वर्तते तत्र सर्वत्रापि। सम्यक्? यत्र तद्बुद्धिरस्ति इत्युक्ते अत्वबुद्धिः इत्यर्थः। एवम् आम् इदानीं पश्यन्तु, एकारे एकारे अत्वबुद्धिः नास्ति, अपि तु एत्वबुद्धिः वर्तते। यत्र प्रधानः अकारः वर्तते तत्र अत्वबुद्धिः अस्ति। सम्यक्? आम्, पश्यन्तु, यदि इदानीम् अवयवेषु प्रधाने प्रधान अकारं निमित्तीकृत्य यत् कार्यं विधीयते तद् कार्यं तस्य तादृशस्य कार्यस्य अवयवेषु निषेधः कर्तुं शक्यते वा? इदानीं पश्यन्तु, प्रधानमकारं निमित्तीकृत्य किञ्चित् कार्यं विहितमस्ति, अकस्सवर्णे दीर्घः इत्यादि कार्याणि विहितानि सन्ति इति चिन्तयन्तु। यदि अवयवेषु प्रधाने क्रियमाणः निषेधः यः वर्तते सः न प्रवर्तते इति वदामः, अकारं प्रधानमकारं निमित्तीकृत्य किञ्चित् कार्यस्य कश्चन किमपि कार्यं प्राप्तं तत्र तस्य निषेधः क्रियमाणः इति चिन्तयन्तु। तर्हि प्रधाने क्रियमाणः निषेधः यः, सः एकारादिषु विद्यमाने अकारे, अवयवभूते अकारे कर्तुं शक्यते वा न वा इति मम प्रश्नः। न शक्यते। किमर्थम्? तत्रापि निषेधः भवति। मुख्ये एव कार्यं भवति खलु, गौणे कार्यं न भवति। न, अस्माभिः इदानीं किम् उक्तं पश्यन्तु, अवयवेषु इदानीं किम् एतावत्पर्यन्तं तैः प्रतिपादितम् इत्युक्ते, अत्वबुद्धिः यत्र अस्ति तत्र केवलं खलु अत्वं निमित्तीकृत्य यत् कार्यं क्रियते तत्र केवलं भवति इति खलु। यत्र
प्राधान्यमस्ति तत्र केवलम्, अर्थात् प्राधान्यं नाम अत्वं यत्र अस्ति तत्र केवलं कार्यं क्रियते, तन्निमित्तकं कार्यं केवलं तत्र आम् तावदेव क्रियते। तर्हि निषेधात्मकं यत् कार्यमस्ति तदपि तत्र केवलं खलु स्यात्, अवयवेषु न स्यात् खलु। न स्यात्। तर्हि पश्यन्तु, अस्माभिः इदानीं लोके एकं लौकिकम् उदाहरणं दर्शयामः। तत्र अत्र दर्शयन्ति ते एव, माषाः न भोक्तव्याः इति निषेधः अस्ति। तर्हि माषाः न भोक्तव्याः इति निषेधः केवलं माषाः न सन्ति, अपि तु क्वचित् अन्येन धान्येन सह तस्य किं कृतं, मिश्रणं कृतमस्ति। तर्हि किं तदस्माभिः भुज्यते वा? न। निषेधः तत्रापि प्रवर्तते खलु। आम् तत्र वस्तुतः माषाः न प्रधानाः अपि तु अवयवभूताः, यतः अन्येन सह मिश्रिताः वर्तन्ते इति कृत्वा। एवं खलु। आम् तर्हि तत्र तु निषेधः क्रियते, तर्हि अत्र इदानीं शास्त्रे न भवति वा? किन्तु न लोकव्यवहारः स्यात् सर्वदा खलु। शास्त्रे वस्तुतः भवति इति। वस्तुतः किम्? न कृपया समापयतु, अनन्तरं। वस्तुतः माषाः न भोक्तव्याः इति यः निषेधः, सः अस्माभिः इदानीं यथा निरूपणं कृतं तदनुसारं पश्यामः, तर्हि केवलं यत्र माषाः केवलं सन्ति तद् न भोक्तव्यम् इत्यर्थः प्राप्यते। यत्र मिश्रणं वर्तते तत्र सः निषेधः न स्यात्। सम्यक् खलु। यत्र यत्र निषेधः न वर्तते तत्र निषेधः न स्यात्। पश्यन्तु, अस्माभिः इदानीम् एतावत्पर्यन्तं किं प्रतिपादितं, यत्र प्राधान्यं वर्तते, हा, अत्वादिबुद्धिः यत्र वर्तते तत्र केवलं कार्यं भवति, अवयवेषु कार्यं न भवति इति खलु चिन्तनं कृतम् एतावत्पर्यन्तम्। आम् एवं खलु। तर्हि यत्र इदानीं प्राधान्येन तदेव केवलमस्ति, तत्र केवलं कार्यं क्रियते इति निरूपितम्। यदि एवम् उच्यते तर्हि माषाः न भोक्तव्याः इति एकः निषेधः वर्तते। अत्र निषेधे तर्हि किं स्यात्, यत्र केवलं माषाः वर्तन्ते तत्र तावदेव अयं निषेधः स्यात्। यत्र तु अन्येन केनचित् धान्येन सह माषाः मिश्रिताः तदा तु सः निषेधः न स्यात्। यथा अकारः स्वतन्त्रः यदि, तर्हि केवलं तत्र कार्यं भवति। यदि सः एकारे मिश्रितः, अर्थात् एकारेण सह तस्य इदानीं किं वर्तते, सः अवयवः, तर्हि तु तत्र कार्यं न क्रियते। तथा अत्रापि स्यात् खलु इति प्रश्नः। आम् अवगतम् अधुना। माषाः न भोक्तव्याः इति यः निषेधः, सः मिश्रेषु द्रव्येषु न स्यात् खलु इति प्रश्नः। किन्तु तत्र अपि तु माषाः एव भवन्ति खलु आचार्य। इति समाधानं भवद्भिः यदुक्तम् इदानीं तत् समाधानं दीयते। अर्थात् तत्र किं भवति इत्युक्ते, यद्यपि अन्येन धान्येन सह वर्तन्ते तथापि तस्य रसः अस्माभिः अनुभूयते, रस आस्वादनं भवति तत्र इति एकं। पुनश्च किन्तु तत्र अयम् अत्र माषाः सन्ति इति बुद्धिरपि भवति अस्माकम्। किन्तु पूर्वं 17 सामिधेन्यो इत्यपि उक्तं किल, तु तत्र तादृशं न पश्यन्तु, पश्यामः। तत्र किम् उक्तमस्ति इत्युक्ते 17 सामिधेन्यो इत्यत्र तु 17 काष्ठानि तत्र किं क्रियते इत्युक्ते, यागकरणसमये मन्त्र उच्चारणपुरस्सरं प्रत्येकमपि काष्ठं संस्थाप्यते। तत्र तैः किम् उक्तम् इत्युक्ते, तावत् किमर्थं कर्तव्यं, 17 खण्डाः संस्थापनीयाः इति नास्ति खलु, तावत् परिमाणयुक्तम् एकमेव काष्ठं स्थापयामः इत्युक्ते तत्र अभिन्ने भेदबुद्धिः न भवति इति उक्तं तैः। एकमेव यदि काष्ठं तर्हि तत्र अभेदः आयाति। तर्हि अभिन्ने एकस्मिन्नेव काष्ठे 17 इति भेदः अस्माभिः कल्पयितुं न शक्यते इति निरूपितम्।
अत्र इदानीं किम् उच्यमानमस्ति इत्युक्ते अत्र कश्चन भेदः उच्यमानः अस्ति। अत्र तु माशाः न भोक् एतस्मात् प्राक् किं निरूपितम् इत्युक्ते तत्र एकारादिषु आकारः वर्तते सत्यं, परन्तु तत्र किं नास्ति, अत्वम् इति पृथक् तत्र बुद्धिः नास्ति अस्माकं। सम्यक् वा? सः भेदेन अस्माभिः न गृह्यते तत्र। परन्तु अत्र इदानीं माशाः इति तर्हि कथं निषेधः इति चेत् तत्र तु यत्र अस्माभिः मिश्रणं क्रियते तत्र यद्यपि माशाः मिश्रिताः सत्यं, तथापि अस्माभिः यदि तद् भुज्यते चेत् तत्र तस्य किं भवति, रुचिः तु अस्माभिः ज्ञायते। पुनश्च तत्र अस्माकं बुद्धिरपि भवति अस्मिन् माशाः सन्ति इति। तर्हि तत्र तद्बुद्धिः पुनश्च तस्य रसः अस्माभिः अनुभूयते इति कृत्वा सः निषेधः प्रवर्तते, यद्यपि मिश्राः सन्ति तथापि इत्यर्थः। ज्ञातं वा? आम् आचार्य। माशाः न भोक्तव्याः इति निषेधस्तु मिश्रेषु अपि वर्तते। किमर्थम् इति चेत् तत्र तद्बुद्धि तद्रस आस्वादन सम्भवात्, तस्य रसः अस्माभिः तत्र अनुभूयते, पुनश्च तद्बुद्धिरपि तत्र भवति इति कृत्वा यद्यपि मिश्रणमस्ति तथापि तत्र निषेधस्तु प्रवर्तते एव इति समाधानं दीयते। अग्रे 17 तत्र 17 सामिधेन्यो भवन्ति इत्यत्र वस्तुतः सामिधेनि इति यः शब्दः वर्तते सः ऋक्वाचकः वर्तते, तथापि प्रकृते इदानीं 17 सामिधेन्यो भवन्ति इत्यत्र काष्ठवाचकः सः शब्दः इति स्वीक्रियते। तत्र प्रकरणात् तथा अर्थः स्वीक्रियते। तत्र सामिधेनि शब्दः ऋचां वाचकः साहचर्यात् काष्ठेषु वर्तते इति अतः उक्तम्। तत्र 17 हस्ते काष्ठे अरत्नी इत्युक्ते तत्र अरत्नी इति परिमाणं यदुच्यमानं तद् अस्माकं हस्तः यः भवति तावत् दीर्घम् एकं काष्ठम् इत्यर्थः तत्र स्वीक्रियते। तर्हि 17 हस्ते काष्ठे 17 हस्तयुक्तम् एकमेव यत् काष्ठं, तत्र 17 हस्तयुक्ते काष्ठे 17 काष्ठानि इति बुद्धिः कदापि भवितुमर्हति वा? एकस्मिन् काष्ठे एकमेव काष्ठं, तत् काष्ठं 17 हस्तपरिमाणयुक्तं वर्तते। तर्हि तादृशे काष्ठे अत्र 17 काष्ठानि सन्ति इति बुद्धिः कदापि भवितुं नार्हति, अपि तु एकमेव काष्ठम् इति बुद्धिः भवति। सत्यं खलु? तर्हि 17 काष्ठानि इति बुद्धिः तत्र भवितुं नार्हति इति कृत्वा एकमेव काष्ठं किं न क्रियते, अग्नौ न अभ्याधीयते, अग्नौ न संस्थाप्यते इत्यर्थः। सम्यक्? तर्हि तथैव अत्रापि एकारे यः अवयवः अकारः इकारश्च तयोः किं वर्तते, अभेदः वर्तते इति कृत्वा तत्र पुनः तदादाय किमपि कार्यं न क्रियते इत्यतः वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षे ये दोषाः पूर्वम् उक्ताः ते सर्वेपि दोषाः वारिताः भवन्ति। स्पष्टं खलु? आम् स्पष्टम्। आम् आचार्य। तर्हि अद्य एतावत् भवतु, अग्रिमं श्वः अनुवर्तयामः। समापयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याया विमुक्तये आयासाय परं कर्म शिल्पनैपुणम्। सर्वेभ्यः धन्यवादाः। पुनः मिलामः। धन्यवादः। धन्यवादाः आचार्य। नमस्कारः आचार्य।